प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी 20 वर्षाणि यावत् बिहार विधानसभा सदसि 5 वर्षाणि यावत् मन्त्रिपदे च प्रवर्तमानकाले जनानां पक्षे विनीतरूपेण स्थित्वा स्वव्यक्तित्वं पालयन् भाजपा युवनेता श्री नितिन् नबीन् भाजपा संघस्य भारत राष्ट्रीय कार्य अध्यक्ष स्थाने नियुक्तः अस्ति। भूतपूर्व अध्यक्षस्य श्री JP नड्डा महोदयस्य कालावधिः 24-द्विसहस्रतमे वर्षे समाप्तः आसीत्। इदानीं श्री नड्डा महोदयः केन्द्र स्वास्थ्य मन्त्री भवति। तत्स्थाने एव अस्य अनुचरपदे एव महाशयोऽयम् अवरोहति। भाजपा संघस्य संविधानमनुसृत्य अध्यक्षस्य कालावधिः 3 वर्षाणि एव। सततं द्विवारम् अध्यक्षपदे आगन्तुं शक्यते। आगामिनि पश्चिमबङ्गाळ, केरला, तमिळ्नाडु, असम, पुदुचेरी राज्यानां निर्वाचनकाले समापन्ने सत्येव देशीय अध्यक्षस्य अस्मिन् विषये महत् प्राधान्यं विद्यते। केवलं 45 वयस्कस्य यूनः अस्य कार्य अध्यक्षनियमनात् भाजपा संघः यूनां प्रातिनिध्यं समाजे संघे च प्रचलितुमेव ईदृशः दृढनिश्चयः चकार इति राष्ट्रीयवृत्तेषु चर्चा अस्ति। प्रमुख जर्मनी राष्ट्रस्य वित्तालयः डॉइच् बैंक तेषां भारतराष्ट्रे प्रवर्तनं स्थगितुं निश्चिकाय। वित्तालयस्य अन्ताराष्ट्रप्रवर्तनानां क्रमीकरणार्थं वर्धितमूल्यप्राप्त्यर्थमेव च भारतवित्तविपण्याः स्थगितत्वं प्रख्यापयति स्म। इत्थं भारतराष्ट्रे सिटी बैंक अपि 22-द्विसहस्रतमे वर्षे तेषां प्रवर्तनं स्थगितं कृतवान् आसीत्। तेषां बिज़नेस् क्रेडिट कार्ड वितरणं च एक्सिस् बैंक भारतीय एक्सिस् बैंक विक्रीणाति स्म। वित्तालयस्य व्यापारनियन्त्रणार्थं केरल अधिष्ठित फेडरल बैंक, कोटक् महिन्द्रा बैंक च रङ्गे आगतौ स्तः। अतीतवर्षे वित्तालयस्य प्रवर्तनं लाभकरमेव आसीत्। यदि वित्तालयस्य नियन्त्रणं लभेत तर्हि अतिसम्पन्नानां व्यापारबन्धं वर्धापयित्वा भारतराष्ट्रे सर्वत्र धनमेखलायां भूरिधन अवसराः लभेयुः इति फेडरल बैंक अधिकृताः प्रतीक्षन्ते। धन्यवादः।